गणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनाशनः कुमारगुरुरीशानपुत्रो मूषिकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शालकः संमितोमितः ऊष्माण्डसामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्घृणिः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मणस्पतिः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिस्थस्तसिन्धुसलिलः पूषदन्तभित् उमाङ्गकेलिकुतुकी मुक्तिदः कुलपालनः किरीटी कुण्डलीहारी गणमाली मनोमयः वैमुख्यः दैत्यश्री पादाहतिचितक्षितिः सद्यो जातस्वर्णमुन्द्रमेखलीदुर्निमित्तहृत् दुःस्वप्नहृत्प्रसहनो गुणीनादप्रतिष्ठितः स्वरूपः सर्वनेत्वाधिवासो वीरासनाश्रयः पीताम्बरः खण्डरतः खण्डेन्दुकृतशेखरः चित्राङ्गश्यामदशनः पालचन्द्रश्चतुर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गजपतिध्वजी देवदेवस्मरः प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादोन्नादभिन्नवराहः वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिधरो देवत्रादादैत्यविमर्दनः शम्भुपत्रोद्भवः शम्भुगोपः शम्भुहास्यभूः शम्भुतेजाः शिवाशोकहारी गौरी सुखावहः उमाङ्गमलदो गौरी तेजो भूस्वर्धुनी भवः नित्यकायो महानादो गिरिवश्वाशुभाननः सर्व